इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। सांगणिक अपराधः, आरक्षि प्रकरणेषु प्रौद्योगिकी, आतंकवादः, प्रतिकूल समाह्वानानि, कारावास संशोधन सादृशेषु विषयेषु गभीरा चर्चा। जयपुरनगरे आरक्षि महानिदेशकाणां महानिरीक्षकाणां च अखिल भारतीय सम्मेलने प्रचलति। प्रधानमन्त्री नरेन्द्रमोदी अपि अस्मिन् सम्मेलने भागं भजति। अद्य भारतस्य प्रथमं सौराभियानम् आदित्य L1 इति उपग्रहः स्वीय अन्तिमायां निर्धारित कक्षायां समाविष्टम्। भारतीय नौसैन्यबलं सोमालिया तटस्य समीपे अपहृतस्य वस्तुवाहकपोतस्य 15 भारतीयैः नागरिकैः सह चालकदलस्य 21 सदस्यान् विमोचितवत्। भारत ऋतुविभागेन संसूचितं यत् आगामि दिनद्वयं यावत् उत्तरभारते तीव्राः शीतस्थितिः भविष्यति। अपि च पुरुषाणां 19 वर्षाभ्यन्तरायां क्रिकेट प्रतिस्पर्धायां भारत दक्षिणाफ्रिका दलयोर्मध्ये त्रैपाक्षिकी प्रतिस्पर्धा दक्षिणा अफ्रीकायाः जोहान्सबर्ग स्थले प्रचलति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्रमोदी जयपुरनगरे आरक्षि महानिदेशकाणां महानिरीक्षकाणां च अखिल भारतीय सम्मेलने भागं भजति। सम्मेलनस्यास्य आयोजनं राजस्थान अन्ताराष्ट्रिय केन्द्रे समनुष्ठीयते। श्रीमोदी श्वः अपि अस्मिन् सम्मेलने उपस्थितो भविष्यति। त्रिदिवसात्मकस्य अस्य सम्मेलनस्य उद्घाटनं गृहमन्त्रिणा अमितशाहेन ह्यः कृतम्। एतस्मिन् सम्मेलने सांगणिक अपराधः, आरक्षि प्रकरणेषु प्रौद्योगिकी, आतंकवादः, प्रतिकूल समाह्वानानि, कारावास संशोधन सादृशेषु विषयेषु गभीरा चर्चा जायते। उपवेशनावधौ राष्ट्रिय सुरक्षा परामर्शदः वरिष्ठाधिकारिणश्च आगतवन्तः। 500 आरक्षि अधिकारिणः विभिन्नानि अभिकरणानि च भागं दृश्य श्रव्य परान्तर्जालीय माध्यमेन भजन्ति। भारतीयान्तरिक्षानुसन्धान संघटनेन अद्य भारतस्य प्रथमं सौराभियानम् आदित्य L1 इति उपग्रहः तस्य अन्तिमायां निर्धारित कक्षायां स्थापितः। इसरो इत्यनेन संघटनेन संसूचितं यत् आदित्य L1 इति उपग्रहः अद्य L1 बिन्दुं सम्प्राप्तवान्। ध्यातव्यमस्ति यत् L1 इति बिन्दुः पृथ्वीतः भूयोऽपि 15 लाख किलोमीटरमितं यावत् दूरे स्थितास्ति। अस्मात् स्थानात् सूर्यस्य दूरता अपि 15 लाख किलोमीटरमितमेव अस्ति। अवधेयं वर्तते यत् आदित्य L1 इति उपग्रहः आन्ध्रप्रदेशस्य श्रीहरिकोटायाः गतवर्षस्य सितम्बर मासस्य 2 दिनाङ्के प्रक्षेपितः। अनुमानमिदमासीत् यत् अयम् उपग्रहः अग्रिम 5 वर्षाणि यावत् स्वीय कक्षायामेव भविष्यति। अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्रमोदी स्वीय आशीर्वचोभिः इसरो संघटनम् अभिसिञ्चितवान्। विश्वासमपि अभिव्यक्तवान् यत् अस्माभिः विज्ञानस्य नवीन सीमा अपि प्राप्स्यते। केन्द्रीय विज्ञान प्रौद्योगिकी मन्त्री डॉ जितेन्द्र सिंहः अपि कथितवान् यत् एतत् भारताय गर्वयुतं वर्षम् अस्ति, यतोहि प्रधानमन्त्रिणा नरेन्द्रमोदिनः दूरदर्शिने नेतृत्वे राष्ट्रेण एका महत्वपूर्णा सफलता समर्जिता, यतः आदित्य L1 इति उपग्रहः स्वीयायाम् अन्तिमायां कक्षायां प्राविशत्। अपि च पृथ्वी सूर्ययोः सम्बन्धे अन्वेषणम् अपि करिष्यति। आदित्य L1 उपग्रहः सूर्यस्य कोरोना इत्याख्यस्य निरीक्षणाय, अध्ययनाय च सम्प्रेषितः भारतस्य प्रथमं सौराभियानम् उपग्रहो वर्तते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
भारतीय नौसैन्यबलं सोमालिया तटस्य समीपे अपहृतस्य वस्तुवाहकपोतस्य MV लीला नार्फोक इत्येतस्य 15 भारतीयैः नागरिकैः सह चालकदलस्य 21 सदस्यान् विमोचितवत्। गुरुवासरे वस्तुवाहकपोतात् अपहरणस्य संकेतं सम्प्राप्य नौसैन्यबलेन स्वीययुद्धपोतं INS चेन्नई इत्यमुं प्रेषयित्वा इदं सागरीयसमुद्धारकार्यं चालितम्। नौसैन्या प्रोक्तं यत् नौसेनायाः अभिजातसागरीयसेना मार्कोस् इति स्वच्छता अभियानं कृत्वा अपहरणकारिणाम् अनुपस्थितेः पुष्टिं कृतवती। भारतीयैः नागरिकैः सह 21 चालकाः च सम्प्रति सुरक्षिताः सन्ति। आगामि दिनद्वयं यावत् पञ्जाब, हरियाणा, चण्डीगढ़, राष्ट्रिय राजधानी दिल्ली राज्येषु तीव्रा शीतस्थितिः भविष्यति। ऋतुविभागेन संसूचितं यत् एतेषु क्षेत्रेषु न्यूनतम तापमानं 6-9 डिग्री सेल्सियस् मितं पर्यन्तं भविष्यति। ऋतुविभागस्य पूर्वानुमानानुसारि आगामि दिनद्वयं यावत् पश्चिमोत्तर भारते घनधूमिका दरीदृश्यते। वाणिज्योद्योग मन्त्री पीयूष गोयलः अद्य कथितं यत् भारतेन गते वित्तीयवर्षे 60 लक्षकोट्यधिकानाम् उत्पादानां निर्यातः विहितः। अद्य भारतीय मानक ब्यूरो इत्येतस्य संघटनस्य 77तमं स्थापनादिवसं दृश्य श्रव्य परान्तर्जालीय माध्यमेन सम्बोधयन् वाणिज्यमन्त्रिणा श्री गोयलेन सबलेन प्रतिपादितं यत् उच्च गुणवत्तायुतं मानकं भारतदेशम् उच्चाकांक्षाः दातुं साहाय्यं करिष्यति। अनेनैव भारतदेशः विकसित राष्ट्रं भवितुं शक्नोति। असौ कथितवान् यत् देशस्य 40,300 जनपदेषु हॉलमार्किंग सौविध्यानि सन्ति। अपि च 4.5 लक्षं वस्तूनां हॉलमार्किंग मानकं प्रतिदिनं क्रियते। राष्ट्रम् आत्मनिर्भरं निर्मातुं प्रशासनस्य प्रयासानां विहितानां प्रशंसां कुर्वता श्री गोयलेन अभिव्यक्तं यत् 14,200 अपेक्षायां साम्प्रतं यावत् क्रीडनकानाम् आयाते 52% अपचितिः समागता। असौ भारतीय मानक ब्यूरो BIS इत्यस्य भूमिकायाः प्रशंसनं कुर्वन् प्रावोचत् यत् सम्पूर्णविश्वेन भारते निर्मितानाम् उत्पादानां गुणवत्ताम् अभिज्ञायते। अत्रावसरे भारतीय मानक ब्यूरो इत्याख्यस्य महानिदेशकः प्रमोद कुमार तिवारी मानकीकरणस्य जागरणाय बलं प्रदत्तवान्। निर्वाचनायोगेन मतदाने प्रयुक्तयोः वीवीपैट इलेक्ट्रॉनिक वोटिंग यन्त्रयोः सम्बद्धे कांग्रेस महासचिवस्य जयराम रमेशस्य आरोपाः विखण्डिताः। प्रोदीरितं यत् निर्वाचनाय EVM इति यन्त्रं पूर्णतया विश्वसनीयम् अस्ति। आयोगेन वक्तव्यमिदं जयराम रमेशस्य पत्रस्य प्रत्युत्तरे कथितम्। ध्यातव्यमस्ति यत् श्रीजयरामेण वीवीपैट इत्येतस्य प्रकरणे चर्चायै INDI इत्येतस्य संघटितदलस्य नेतृभिः साकम् आयोगेन सह सम्मेलनाय अभ्यर्थनं कृतम् आसीत्। संयुक्त राष्ट्रस्य मानवविषयकस्य उपमहासचिवेन मार्टिन ग्रिफिथ इत्यनेन ह्यः प्रोक्तं यत् इस्राएल देशे हमासस्य आक्रमणानन्तरं गजाक्षेत्रः निवासाय अयोग्यः रिक्तः च जातः। एकस्मिन् वक्तव्ये असौ समुदीरितवान् यत् अक्टोबर मासस्य 7 दिनाङ्के जातस्य आक्रमणस्यानन्तरं गजाक्षेत्रः शान्तिरहितः जातः। पुरुषाणां 19 वर्षाभ्यन्तरायां क्रिकेट प्रतिस्पर्धायां भारत दक्षिणाफ्रिका दलयोर्मध्ये त्रैपाक्षिकी प्रतिस्पर्धा दक्षिणाफ्रिकायाः जोहान्सबर्ग स्थले प्रचलति। प्रतिस्पर्धायाः पूर्वं भारतेन पणकं विजित्य कन्दुकक्षेपणं स्वीकृतम्। इति वार्ताः।